दशमस्कन्धः अथ द्वात्रिंशोऽध्यायः 32nd chapter. श्रीशुक उवाच इति गोप्यप्रगायन्त्यः प्रलपन्त्यश्च चित्रधा विदुः सुस्परं राजन् कृष्णदर्शनलालसाः श्रीशुक उवाच इति गोप्यप्रगायन्त्यः प्रलपन्त्यश्च चित्रधा प्रवृतस्वस्वरं राजन् कृष्णदर्शनलालसाः तासाम् आविरभूच्छौरिः स्मयमानमुखाम्बुजः पीताम्बरधरस्रग्भिः साक्षान्मन्मथमन्मथः आविरभूच्छोरिः स्मयमानमुखाम्बुजः पीताम्बरधरस्रग्भिः साक्षान्मन्मथमन्मथः तं विलोक्यागतं प्रेष्टम् प्रीत्युत्फुल्लदिशो बलाः तस्तुः युगपत्सर्वाः तन्वप्राणमिवागतम् विलोक्यागतं प्रेष्ठम् प्रीत्युत्फुल्लदिशो बलाः उत्तस्तुः युगपत्सर्वाः तन्वप्राणमिवागतम् काचित्कराम्बुजं शौरेः काचित्कराम्बुजं शौरेः गृहे अञ्जलिना मुदा अंजलिना मुदा काचिद्दधार तद्भावम् हंसे चन्दनरूषितम् काचित्कराम्बुजं शौरेः गृहे अञ्जलिना मुदा काचिद्दधार तद्बाहुम् हंसे चन्दनरोषितम् काचित् अञ्जलिना गृह्णात् अंजलिना गृह्णात् तन्वीताम्बूलचर्वितम् तन्वीताम्बूलचर्वितम् एकाददङ्घ्रिकमलम् एकाददङ्घ्रिकमलम् सन्तप्तास्तनयोरधात् सन्तप्तास्तनयोरधात् काचित् अञ्जलिना गृह्णात् तन्वीताम्बूलचर्वितम् एकाददङ्घ्रिकमलम् सन्तप्तास्तनयोरधात् एका भ्रुकुटिमाबध्य प्रेमसंरम्भविह्वला सन्दष्टदशनच्छदा सन्दष्टदशनच्छदा
एकाभ्रुकुटिमाबध्य प्रेम संरम्भ विह्वला नजीवीक्षत्कटाक्षेपैः सन्तष्टदशनक्षदा अपरानिमिषद्विभ्याम् अपरानिमिषद्विभ्याम् नानातन्मुखाम्बुजम् दुषाणातन्मुखाम्बुजम् आपीतमपि नातृप्यत् आपेतमपि नातृप्यत सन्तः तच्छरणं यथा सन्तः तच्छरणं यथा अपरानिमिषद्विभ्याम् दुषाणातन्मुखाम्बुजम् आपेतमपि नातृप्यत सन्तः तच्छरणं यथा काचिन्नेत्ररन्ध्रेण काचिन्नेत्रबन्धेन विधिकृत्य निमील्य च हृदि च पुलकाङ्ग्युपगुह्यास्ते पुलकाङ्ग्युपगुह्यास्ते योगीवानन्दसंप्लुता योगीवानन्दसंप्लुता काचिन्नेत्रबन्धेन हृदि कृत्य निमील्य च पुलकाङ्ग्युपगुह्यास्ते योगीवानन्दसंप्लुता सर्वास्ता केशवालोक सर्वास्ता केशवालोक परमोत्सवनिर्वृताः रघुर्विरहजं तापम् जगविरहन्तापम् राज्ञं प्राप्य यथा जनाः राज्ञं प्राप्य यथा जनाः सर्वास्ताः केशवालोका परमोत्सवनिर्वृताः जगविरहजं तापम् राज्ञं प्राप्य यथा जनाः प्राभिर्विधूतशोकाभिः ताभिर्विधूतशोकाभिः भगवान् अच्युतो वृतः भगवान् अच्युतो वृतः यरोचताधिकं तात विरोचताधिकं तात पुरुषः शक्तिभिर्यथा पुरुषः शक्तिभिर्यथा ताभिर्विधूतशोकाभिः भगवान् अच्युतो वृतः विरोचताधिकं तात पुरुषः शक्तिभिर्यथा समादाय कालिन्ध्या समादाय कालिन्द्या निर्विश्य पुलिनं विभुः निर्विश्य पुलिनं विभो न सत्कुन्दमन्दार विकसत्कुन्दमन्दार सुरभ्यनिलषट्पदम् सुरभ्यनिलषट्पदम् समादाय कालिन्द्या निर्विश्य पुलिनं विभो विकसत्कुन्दमन्दार सुरभ्यनिलषट्पदम् शरश्चन्द्रांशु सन्दोह शरच्चन्द्रांशुसन्दोह हस्तदोषातमः शिवम् ध्वस्तदोषातमः शिवम् कृष्णाया हस्ततरला कृष्णाया हस्ततरला चितकोमलवालुकम् शरच्चन्द्रांशुसन्दोह ध्वस्तदोषातमः शिवम् कृष्णाया हस्ततरला चितकोमलवालुकम् तद्दर्शनाह्लादविधूतहृद्रुजो मनोरथान्तं श्रुतयो यथा ययुः
संश्रुतयो यथा ययोः नैरुत्तरीयै कुचकुङ्कुमाङ्कितैः त्रैरुत्तरीये कुचकुङ्कुमाङ्कितैः त्रैरुत्तरीये कुचकुङ्कुमाङ्कितैः अचीक्लिपन् आसनम् आत्मबन्धने अचीकृपन्नासनमात्मबन्धने अचीकृपन्नासनमात्मबन्धने तद्दर्शनाभ्यासविधूतहृद्युजो मनोरथार्थं श्रुतयो यथा ययोः स्वैरुत्तरीये कुचकुङ्कुमाङ्कितैः अचीकृपन्नासनमात्मबन्धने भद्रोपविष्टो भगवान् स ईश्वरो तत्रोपविष्टो भगवान् स ईश्वर तत्रोपविष्टो भगवान् स ईश्वर योगेश्वरान्तर्हृदि कल्पितासनः योगेश्वरान्तर्हृदि कल्पितासनः योगेश्वरान्तर्हृदि कल्पितासनः प्रकाशगोपी परिषद्गतोर्चितः प्रकाशकोऽपि परिषद्गतोर्चितः प्रकाशकोऽपि परिषद्गतोर्चितः त्रैलोक्यलक्ष्येकपदं वपुर्ददत् त्रैलोक्यलक्ष्येकपदं वपुर्दधत् त्रैलोक्यलक्ष्येकपदं वपुर्दधत् तत्रोपविष्टो भगवान् स ईश्वरो योगेश्वरान्तर्हृदि कल्पितासनः प्रकाशकोऽपि परिषद्गतोर्चितः त्रैलोक्यलक्ष्येकपदं वपुर्दधत् सभाजयित्वा तमनङ्गदीपनम् सभारयित्वा तमनङ्गदीपनम् सभारयित्वा तमनङ्गदीपनम् सहासलीलेक्षणविभ्रमभ्रुवा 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 संस्पर्शनेनाङ्ककृताङ्घ्रिहस्तयोः स्पर्शनेनाङ्कृताङ्घ्रिहस्तयोः संस्पर्शनेनाङ्कृताङ्घ्रिहस्तयोः संस्तुत्य ईषत् कुपिता बभाषिरे ईषत्कुपिता बभाषिरे संस्तुतिरीषत्कुपिता बभाषिरे सभारयित्वा तमनङ्गदीपनम् सहासलीलेक्षणविभ्रमभ्रुवा संस्पर्शनेनाङ्कृताङ्घ्रिहस्तयोः संस्तुत्य ईषत्कुपिता बभाषिरे रूप्य ऊजुः गोप्यऊचः गोप्यऊचः भजतोऽनुभजन्त्येक भजन्त्येका एतद्विपर्ययम् एतरेतद्विपर्ययम् मोभयांश्च भजन्त्येक गोभयांश्च भजन्त्येक एतन्नो भूति साधु भोः ब्रूहि साधुभोः एतन्नो ब्रूहि साधुभोः गोप्यऊचः भजतोऽनुभजन्त्येका एतद्विपर्ययम् गोभयांश्च भजन्त्येक एतन्नो ब्रूहि साधुभोः श्रीभगवानुवाच भगवानुवाच श्रीभगवानुवाच यो भजन्ति ये सख्यः भजन्ति ये सख्यः यथा भजन्ति ये सख्यः स्वार्थैकान्तोऽध्यमाहिते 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 न तत्र सौहृदं धर्मः तत्र सौहृदं धर्मः तत्र सौहृदं धर्मः स्वार्थार्थं तद्धि नान्यथा स्वार्थार्थं दद्धिनान्यथा स्वार्थार्थं दद्धिनान्यथा श्रीभगवानुवाच यथा भजन्ति ये सख्यः स्वार्थैकान्तोऽध्यमाहिते न तत्र सौहृदं धर्मः दद्धिनान्यथा भजन्त्या भजतो ये वै भजन्त्य भजतो ये वै भजन्त्य भजतो ये वै करुणापितरो यथा करुणापितरो यथा करुणापितरो यथा धर्मो निरवपादोऽत्र धर्मो निरवपादोऽत्र धर्मो निरवपादोऽत्र सौहृदं च सुमध्यमाः सौहृदं च सुमध्यमाः सौहृदं च सुमध्यमाः
भजन्त्य भजतो ये वै करुणापितरो यथा धर्मो निरपवादोऽत्र स्वहृदं च सुमध्यमाः भजतोऽपि न वै केचित् भजतोऽपि न वै केचित् भजन्त्यभजतः कुतः भजन्त्यभजतः कुतः आत्मा रामाह्याप्तकामा आत्मारामाह्याप्तकामा अकृतज्ञा गुरुद्रुकः भजतोऽपि न वै केचित् भजन्त्यभजतः कुतः आत्मारामाह्याप्तकामा कृतज्ञगुरुद्रोहः नाहं तु सख्यो भजतोऽपि जन्तून् नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीशाम् अनुवृत्तिवृत्तये अनुवृत्तिवृत्तये साधनो लब्धधने विनष्टे यथा धनो लब्धधने विनष्टे चिन्तयान्यन्निवृतो न वेद चिन्तयान्यन्निभृतो न वेद नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीशामनुवृत्तिवृत्तये यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतो न वेद एवं मदर्थोञ्चितलोकवेदस्वानां दिवो मय्यनुवृत्तये बलाः एवं मदर्थोऽधिलोकवेदस्वानां दिवो मय्यनुवृत्तये बलाः एवं मदर्थोऽधिलोकवेदस्वानां दिवो मय्यनुवृत्तये बलाः मया परोक्षं भजतातिरोहितम् मया परोक्षं भजतातिरोहितम् मा सूयितुं मार्हत तत्प्रियं प्रियाः तत्प्रियं प्रियाः एवं मदर्थोज्जितलोकवेदस्वानां दिवो मय्यनुवृत्तये बलाः मया परोक्षं भजतातिरोहितम् मासोयितं मार्हत तत्प्रियं प्रियाः न पारयेऽहं निरवध्य संयुजा पारयेऽहं निरवध्य संयुजाम् प्रसादुकृत्यं विबुधायुषापि वः साधुकृत्यं विबुधायुषापि वः रामा भजन् दुर्जरगेहशृङ्खलाः यामा भजन् दुर्जरगेहशृङ्खलाः संभृश्य तद्वः प्रतियातु साधुना संपृष्टतत्त्वः प्रतियातु साधुना पारयेऽहं निरवध्य संयुजाम् साधुकृत्यं विबुधायुषापि वः यामा भजन् दुर्जरगेहशृङ्खलाः संपृष्टतत्त्वः प्रतियातु साधुना श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपी सान्त्वनं नाम पूर्वार्धे रासक्रीडायां गोपीसान्त्वनं नाम द्वात्रिंशोऽध्यायः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीसान्त्वनं नाम 35 श्रीहरये नमः श्रीहरये नमः
गोपिका जीवनस्मरणं गोविन्दा गोविन्द